सर्वेभ्यो नमो नमः। मम नाम पूजिता। अहं शिक्षाशास्त्री द्वितीयवर्षं पठन्ती अस्मि। अद्य वयं नीतिशतके दशमश्लोकं पठामः। विद्यानामनरस्य रूपमधिकं प्रच्छन्नगुप्तं धनं विद्याभोगकरी यशः सुखकरी विद्यागुरूणां गुरुः विद्याबन्धुजनो विदेशगमने विद्यापरादेवता विद्याराजसु पूज्यते न हि धनं विद्याविहीनः पशुः। विद्यानामनरस्य रूपमधिकं प्रच्छन्नगुप्तं धनं विद्याभोगकरी यशः सुखकरी विद्यागुरूणां गुरुः विद्याबन्धुजनो विदेशगमने विद्यापरादेवता विद्याराजसु पूज्यते न हि धनं विद्याविहीनः పశుః। అర్థాత్ విద్య అనేది మనం రహస్యంగా దాచిపెట్టుకునే ధనం లాంటిది. అంటే చదువుకున్న వారికి విద్య రహస్య ధనం లాంటిది. మానవులకు చదువు అందాన్ని, కీర్తిని, సుఖాన్ని ఇస్తుంది. విద్యయే గురువు, విదేశాలలో బంధువు, దైవం కూడాను. ఈ భూమి మీద విద్యకు సాటి అయిన ధనం ఏదీ లేదు. రాజుల చేత పూజింపబడేది విద్య. విద్య లేని వ్యక్తి ఒక పశువుతో సమానం.